గోల్డ్, ట్రస్టెడ్ గోల్డ్ బయర్స్. మీరు తాకట్టు పెట్టిన బంగారాన్ని విడిపించి ఈ రోజు ఉన్న మార్కెట్ ధరకు కొనబడను. भूमिं विश्वतो भृत्वा चतुष्टदशाः यो देवेभ्य आतपति यो देवानां पुरो ब्रह्मणो विद्यात् तस्य देवा पार्श्वे नक्षत्रं मनिषाणः अमुं मनिषाण सर्वं मनिषेदं पुरुषस्तद्विश्वमुपजीवति पतिं तत्त्वन्नारायणः परः अन्तमव्ययं कविगुंसाभ्यः ततो धर्माणि धारयन् कृष्णाः कर्माणि पश्यन् सदा पश्यन्ति धूरयः दिवीव च यवो जागृवांसस्सविन्नीं सुवर्णरजतस्रजा हस्तिनाद प्रमोदिनी श्रियं देवीमुपहेवीर्जुषताम् वांसोऽस्मिता यच्युतवल्लभाम् धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् वन्ति श्रवणामृतस्य गोयो विचक्रमे महीन् दिवं पृथिवीमन्तं यजमानाय कृण्वती गृणाहि घृतवती सवितराधिपत्यैः पयस्वतीरन्तिराशानो बृहस्पतिर्मातरिश्वोतवायुः सन्धुवाना वाता अभिनो गृणन्तु सह वीर्यं करों शान्तिः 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 वाचेया मन्त्रकृता मन्त्रपदयः परा धर्म्यं वदिष्ये तस्मा अहमिदमुपस्तरणमुपस्मनुष्येभ्यस्तम् ॐ शान्तिः शान्तिः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यैवास्त्वधिपत्योऽस्मान् द्वेष्टि मा प्रतिष्ठायाश्च वात आसिन्धोरापरावतः वात आवातु भेषजम् निःशान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमाः शान्तिर्नक्षत्राणि पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरन्तु मामागश्रीश्च ह्रीमानः शरीरस्य मध्यात् समा अन्तरिक्षं दिवन्दाधार पृथिवीम् आचार्यः पूर्वरूपम् अन्ते रूपं प्रजासन्धिः प्रजननगो सन्धाजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्ग्येण लोकेन यश्छन्दसा वृषभो विश्वरूपः छन्दोभ्योऽध्यवृतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासं शरीभूरिविश्रुवम् ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपा देवि तन्वाना वाणाचीरमात्मनः वासागुंसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियभावः ओमशां पशुभिः सह स्वाहा आमायन्त ब्रह्म निस्वाहा श्रेयानवस्य सोऽसा निस्वाहा तन्त्वा भग
सहस्राक्षः सहस्रपात् भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दि एतावानस्य महिमा अतो ज्यायागश्च पूरुषः पादोऽस्य विश्वपुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्मध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतं यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे छन्दो चोभयादतः गावोह जज्ञिरे तस्मात् तस्माज्जाता अजावयः एवं विद्वानमृत इह भवति नान्ये साध्याः सन्ति देवाः अद्भियः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा अन्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवे पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुजं ब्राह्मणपत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तं रात्र उत्तममहद्भवति सर्वस्याप्यै सर्वस्य जित्यै सर्व And for more videos, Please subscribe to iDream channel. Subscribe to iDream Media. Please subscribe to iDream. Please subscribe to iDream. Please subscribe iDream. And please subscribe to iDream. For more videos, subscribe to iDream. please like, share, and subscribe to the channel. Congratulations, iDream. Subscribe to iDream. Subscribe to iDream. So subscribe to iDream Media. iDream team అందరికి హ్యూజ్ కంగ్రాచులేషన్స్. Please subscribe iDream Media. Please subscribe to iDream. Subscribe iDream. Please subscribe to iDream. iDream అంటే నా కళల ఛానల్ను సబ్స్క్రైబ్ చేసుకున్న నోరు తిరుగుతలేదు, మీరైతే గంట గుర్తు కొట్టండి. For more such videos, please subscribe to iDream. Subscribe to iDream. Please subscribe to iDream. Please subscribe iDream Media. Please do subscribe to iDream. Please subscribe to iDream Media. For best entertainment and information, please subscribe iDream. And don't forget to subscribe to iDream.